आजच्या व्हिडिओमध्ये आपण ऋषीप्रणीत गणपतीस्तव अर्थात ऋषींनी एकत्रित येऊन केलेलं गणपतीचं स्तवन याचा पाठ करणार आहोत अथ ऋषीप्रणितो गणपतीस्तव हा श्रीगणेशाय नमः ऋषिरुवाच अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णं परं निर्गुणं निर्विशेषं निरीहम् परब्रह्मरूपं गणेशं भजेम गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यं मुनिधेयमाकाशरूपं परेशम् परब्रह्मरूपं गणेशं भजेम जगत्कारणं कारणज्ञानस्वरूपम् सुरादिं सुखादिं गणेशं गुणेशम् जगद्व्यापिनं विश्ववन्द्यं सुरेशम् परब्रह्मरूपं गणेशं भजेम रजो यो गतो ब्रह्मरूपं श्रुतिज्ञम् सदा कार्यसक्तं हृदाचिन्त्यरूपम् जगत्कारणं सर्वविद्यानिधानम् परब्रह्मरूपं गणेशम् नता स्मः सदा सत्ययोग्यं मृदा क्रीडमानं जगत्पालयन्तम् अनेकावतारं निजज्ञानहारम् सदा विश्वरूपं गणेशं नमामः तमोयोगिनं रुद्ररूपं त्रिनेत्रं जगद्धारकं तारकं ज्ञानहेतुम् अनेकागमैस्वं जनं बोधयन्तम् सदा सर्वरूपं गणेशं नमामः महारं जनाज्ञानहारं त्रैवेदसारं परब्रह्मसारम् मुनिज्ञानकारं विदूरे विकारम् सदा ब्रह्मरूपं गणेशं नमामः निजैरोषधीस्तर्पयन्तं कराद्यैस् सुरौघान् कलाभिः सुधाविणीभिः दिनेषां सुन्तापहारं गणेशं नमामः प्रकाशस्वरूपं नमो वायुरूपं विकारादिहेतुं कलाभारभूतम् अनेकक्रियानेकशक्तिस्वरूपं सदाशक्तिरूपं गणेशं नमामः प्रधानस्वरूपं महत्तत्वरूपं धराचारिरूपं दिगीशादिरूपम् असत्स्वरूपं जगद्धेतुरूपं सदा विश्वरूपं गणेशं नता स्मः नस्थापयेदङ्घ्रियुग्मे जनो विघ्नसङ्घातपीडां लभेत लसत्सूर्यबिन्दे विशाले स्थितोऽयं जनो ध्वान्तपीडां कथं वा लभेत वयं भ्रामिता सर्वथा ज्ञानयोगा दलब्धस्तवाङ्घ्रिं बहून् वर्षपूगान् इदानीमवाप्तास्तवैव प्रसादात् प्रसन्नान् सदा पाहि विश्वम्भराद्य एवं स्तुतो गणेशस्तु सन्तुष्टो भून्महामुने कृपया परयोपेतोभिधातुमुपचक्रमे इति ऋषि प्रणीतो गणपतिस्तव सम्पूर्ण कुण्डलिका वरदा हरिविठन श्रीज्ञानदेव तुकारं पण्ढरिनाथ भगवान् के जय माौली ज्ञानेश्वर महाराज के जय जगद्गुरुतुकारं महाराज के जय वरद विनायक भगवान की जय